आगच्छन्ति। नो चेत् गूगल कैलेंडर मध्ये अपि वयम् इवेंट् स्थापयितुं शक्नुमः प्रति रविवासरम्। अथातः प्रारभ्यते मित्रभेदो नाम प्रथमं तन्त्रम्। मित्रभेदो नाम प्रथमं तन्त्रमिति तत्र तत्र किमस्ति इति पश्यामः। यस्य अयम् आदिमः श्लोकः। इदानीं मित्रभेदो नाम प्रथमतन्त्रस्य आरम्भः। अतः प्रारभ्यते मित्रभेदः नाम प्रथमं तन्त्रम्। यस्य अयम् आदिमः श्लोकः। वर्धमानो महान् स्नेह सिंह गोवृषयोर्वने पिशुनेन अतिलुब्धेन जम्बुकेन विनाशितः इति। वर्धमानो महान् स्नेहः सिंह गोवृषयोर्वने पिशुनेन अतिलुब्धेन जम्बुकेन विनाशितः इति प्रथमः श्लोकः। तत्र एवमस्ति, एक आरम्भश्लोकः एषः। एक कथा अस्ति अग्रे, तस्य आरम्भः एषः। वने, कस्मिंश्चित् वने सिंहस्य केन सह, सिंहस्य तथा गोवृषयोः, वृषः इति तत्र वृषभः इत्यर्थः। तत्र वृषभस्य च कश्चन वृषभः, एकः सिंहः। सिंहस्य गोवृषस्य गर्दभस्य च वने महान् स्नेहः वर्धमानः। महान् स्नेहः इत्युक्ते महान् स्नेहः जातः। तत्र तेषां स्नेहस्य किं जातम् इत्युक्ते पिशुनेन अतिलुब्धेन जम्बूकेन सह स्नेहः विनाशितः। कश्चित् पिशुनः नाम लुब्धः, पिशुनः नाम कृपणः। तादृश कृपणः अतिलुब्धः कश्चन जम्बूकः नाम फोक्स्, तत्र शृगालः। तेन जम्बूकेन किं कृतं, तयोः मध्ये यः स्नेहः आसीत् तादृश जम्बूकाः बहवः समाजे भवन्ति। यत्र महान् स्नेहः भवति तत् नाशयन्ति। तर्हि वर्धमानो महान् स्नेहः सिंहगो वृषयोर्वने पिशुनेन अतिलुब्धेन जम्बुकेन विनाशितः इति। तत्र जम्बुकेन किं कृतं, जम्बुकेन तेषां तयोः गोवृषभयोः वर्धमानः महान् स्नेहः विनाशितः इति एक आरम्भश्लोकः तस्य। तद्यथा अनुश्रूयते, तां कथाम् इदानीम् आरम्भं करोति। कथं तदभवत् इति, तर्हि तद् यथा अनुश्रूयते। तत्र किमस्ति, अस्ति दाक्षिणात्ये जनपदे महिला नाम नगरं। दक्षिणदेशे, दाक्षिणात्यप्रदेशे दक्षिणदेशे महिलारोप्यं नाम जनपदं नगरम् आसीत्। तत्र धर्मोपार्जितभूरिविभवः वर्धमानको नाम वणिक्पुत्रो बभूव। कश्चन वणिजः पुत्रः, महान् धनवान् अस्ति सः। वर्धमानको नाम, तस्य नाम अस्ति वर्धमानकः इति तस्य नाम। सः धर्मोपार्जितभूरिविभवः, वर्धमानको नाम वणिक्पुत्रः। सः किं कृतवान् अस्ति, सः वर्धमानकः वणिक्पुत्रः धर्मोपार्जितभूरिविभवः अस्ति। धर्मोपार्जितभूरिविभवः इत्युक्ते धर्ममार्गेण वाणिज्यं कृत्वा किं कृतवान्, भूरिविभवः अस्ति। इदानीं भूरिविभवः इत्युक्ते सः बहून् सम्पादितवान् इत्यर्थः। महतीं सम्पत्तिं सम्पादितवान् आसीत्। तदेव उक्तवान्, धर्मोपार्जितभूरिविभवः वर्धमानो नामकः वणिक्पुत्रः बभूव। तस्य कदाचित् रात्रौ शय्यारूढस्य चिन्ता समुत्पन्ना। सर्वदा चिन्ता निद्रारम्भे भवति। तदा एतस्यापि निद्रारम्भकाले चिन्ता जाता। कीदृशी चिन्ता जाता, कदाचित् रात्रौ शय्यारूढस्य इत्युक्ते शयानः आसीत्। तदा रात्रौ यदा शयानः आसीत् तदा किं भवत्, चिन्ता समुत्पन्ना। तस्य मनसि काचित् चिन्ता समुत्पन्ना आविर्भूता। का चिन्ता, यत् प्रभूतेऽपि वित्ते
अर्थोपायाः चिन्तनीयाः कर्तव्याश्चेति यथेष्टं धनमस्ति तस्य हस्ते, धनस्य कापि न्यूनता अस्ति, तथापि सः रात्रौ निद्राकाले चिन्तयति, किं चिन्तयति? प्रभूतेऽपि वित्ते, अर्थात् किमपि वा भवतु, यद्यपि मम समीपं पर्याप्तं धनमस्ति, किं वदति सः? यत् प्रभूते वित्ते अपि मम हस्ते प्रभूतं धनमस्ति, तथापि किं करणीयमिति वदति? अर्थोपायः चिन्तनीयाः, इतोपि अर्थोपायः मया चिन्तनीयाः, इतोपि अर्थसम्पादनं मया करणीयं, कर्तव्याश्चेति, अर्थात् यद्यपि मम समीपे पर्याप्तं धनमस्ति तथापि इतोपि धनसम्पादनस्य उपायाः चिन्तनीयाः, आचरणीयाश्च। कर्तव्याश्च इत्युक्ते कर्तव्यं नाम आचरणीयम् इत्यर्थः, आचरणीयाश्च इति सः चिन्तितवान् मनसि। तर्हि तदर्थं किं करणीयम् इति चेत् तस्य महत्त्वं प्रतिपादयति सः। यतः किमर्थम् अहम् एवं चिन्तयामि, मम मनसि एवं विचारः किमर्थम् आगच्छति, सः वदति यतः उक्तं च, किम् उक्तमस्ति? न हि तद् विद्यते किञ्चित् यद् अर्थेन न सिद्ध्यति, यत्नेन मतिमान् तस्मात् अर्थमेकं प्रसादयेत् इति। न हि तद् विद्यते किञ्चित् यद् अर्थेन न सिद्ध्यति, यत्नेन मतिमान् तस्मात् अर्थमेकं प्रसादयेत्। यस्य अर्थः तस्य मित्राणि, यस्यार्थाः तस्य बान्धवाः, यस्यार्थः स पुमान् लोके, यस्यार्थः स च पण्डितः इत्युच्यते इति श्रूयते इति वदति सः। किं किमस्ति? अहं श्लोकद्वयस्य विवरणं करिष्यामि। लोके एवमस्ति, न हि तद् विद्यते किञ्चित् अर्थेन न सिद्ध्यति इति। लोके तादृशं किमपि वस्तु नास्ति, लोके तादृशं किमपि वस्तु नास्ति यत् धनेन साधयितुं न शक्यते इति। तद् विद्यते किञ्चित् अर्थेन न सिद्ध्यति, अर्थात् किमपि वस्तु लोके तथा नास्ति यत् धनेन न सिद्ध्यति इति, न शक्यते इति। अतः मतिमान् इत्युक्ते बुद्धिमान्, मतिमान् इत्युक्ते बुद्धिमान् किं करणीयं? यत्नेन, महता प्रयत्नेन जनः यत्नेन किं करणीयं? धनमेकम् अवश्यं प्रसादयेत्, धनमेकम् अवश्यं प्रसादयेत्। प्रसादयेत् इत्युक्ते सम्पादयेत् इति। एतदेव प्रमाणवाक्यं नास्ति, एतद् आरम्भः अस्ति। अग्रे कथायाः अग्रे गच्छति तदा धनं तथा किमपि नास्ति इति ज्ञायते। इदानीम् एतद् न चिन्तनीयं, पञ्चतन्त्रम् एतद् वदति वा धनसम्पादनं करणीयम् इति, तथा नास्ति। एतत् सर्वं भिन्न चिन्तनं। तर्हि प्रथमम् एवमस्ति, न हि तद् विद्यते किञ्चित् अर्थेन न सिद्ध्यति, यदर्थेन न सिद्ध्यति, यत्नेन मतिमान् तस्मात् अर्थमेकं प्रसादयेत्। पुनः किमुक्तं? द्वितीयश्लोकः, यस्यार्थः तस्य मित्राणि। पश्यतु, लोके कथं भवति? यस्य सकाशे धनमस्ति तस्य मित्राणि भवन्ति। यस्यार्थाः तस्य मित्राणि, यस्य अर्थाः तस्य बान्धवाः। यस्य हस्ते धनमस्ति तस्य बान्धवाः भवन्ति, अन्यथा बान्धवाः न भवन्ति। यस्य अर्थाः सः पुमान्, यस्य धनमस्ति स एव वस्तुतः पुरुषः इति जनाः वदन्ति। पुनः किमस्ति अग्रे? स एव पण्डितः, यस्यार्थः स पुमान् लोके, यस्यार्थाः स च पण्डितः, स एव पण्डितः। धनं हस्ते अस्ति चेत् सः पण्डितः इत्यपि जनाः वदन्ति। यदि ओरिजिनल् पाण्डित्यम् अस्ति चेदपि धनं नास्ति चेत् जनाः न अङ्गीकुर्वन्ति इति लोकविचारः। पुनः अग्रे वदति, पुनः अग्रे किमस्ति? न सा विद्या न तद्दानं न तच्छिल्पं न सा कला न तस्थैर्यं हि धनिनां याचकैः यन्न गीयते। याचकैः यन्न गीयते, याचकाः यदि स्तवनं न कुर्वन्ति, न गीयते, तर्हि तादृशस्थैर्यं वा न सा विद्या, सा विद्या तु विद्या नास्ति, न तद्दानं न तद्दानमपि नास्ति, न तच्छिल्पं न कौशल्यं नास्ति, न सा कला न तस्थैर्यं हि धनिनां याचकैः यन्न गीयते। अर्थात् धनिनां
याचकैः यत् न गीयते अर्थात् याचकैः किं करणीयं भवति सर्वदा स्तवनं करणीयं तदेव एतस्य महत्त्वं भवति अन्यथा तस्य महत्त्वं न भवति इति आशयः पुनः अग्रे वदति इह लोके हि धनिनां परोऽपि स्वजनायते स्वजनोऽपि दरिद्राणां सर्वतो दुर्जनायते किं भवति सः वदति इह लोके धनिनां परोऽपि परोऽपि इत्युक्ते परः अस्ति सः अस्मिन् लोके धनवतां विषये शत्रुः अपि सज्जनः इव व्यवहरति शत्रुत्वमस्ति तथापि किं करोति परः अपि शत्रुरपि परः नाम शत्रुरपि किं करोति स्वजनायते स्वजनायते इत्युक्ते स्वकीयाः भवन्ति स्वजनः अपि दरिद्राणां सर्वदा दुर्जनायते यदि स्वजनः भवति कस्यचित् दरिद्रस्य सः दुर्जनायते तस्य पुरतः तं दृष्ट्वा दुर्जनायते दुर्जनमिव व्यवहारं करोति कारणं सः दरिद्रः तेन सह कोऽपि लाभः नास्ति यदि एवं स्वभावः लोके एतत् पश्यतु स्वजनो इहलोके हि धनिनां परोऽपि स्वजनायते अनन्तरं स्वजनोऽपि दरिद्राणां सर्वदा दुर्जनायते इति उक्तम् अर्थेभ्यो हि वृद्धेभ्यः संवृत्तेभ्यस्ततस्ततः प्रवृत्तन्ते क्रिया सर्वा पर्वतेभ्य इवापगाः इति अर्थात् कथमस्ति अर्थेभ्यो हि वृद्धेभ्यः वृद्धेभ्यः वर्धितेभ्यः अर्थेभ्यः इति वृद्धेभ्यः अर्थेभ्यः इत्युक्ते एवं प्रवृद्धेन धनेन वृद्धेभ्यः धनेभ्यः इति प्रवृद्धेभ्यः अर्थेभ्यः अर्थात् वर्धितेभ्यः धनेभ्यः वर्धितेन धनेन संवृत्ति वृद्धेभ्यः संवृद्धेभ्यः अर्थेभ्यः ततः क्रियाः सर्वाः प्रवर्तन्ते एवं प्रवृद्धेन धनेन सर्वाः क्रियाः अपि साधयितुं शक्यन्ते सर्वाः क्रियाः अपि साधयितुं शक्नुवन्ति कथं यदा पर्वतेभ्यः इव अपगाः इति पर्वतेभ्यः नद्यः यदा प्रभवन्ति पर्वतेभ्यः नद्यः यदा प्रभवन्ति तथैव सञ्चितेभ्यः प्रवृद्धेभ्यः धनेभ्यः सर्वाः क्रियाः प्रवर्तन्ते इत्यर्थः तत्र एतदस्ति पश्यतु एकवारं पुनः प्रवर्तन्ते क्रिया अर्थेभ्योभिः वृद्धेभ्यः संवृत्तेभ्यस्ततस्ततः प्रवर्तन्ते क्रिया सर्वाः किं भवति पुनः पर्वतेभ्य इवापकाः इति पर्वतेभ्यः नद्यः इव किं भवति स्वाः क्रियाः प्रवर्तन्ते इति अर्थः अग्रे पूज्यते यद् अपूज्योऽपि यद् अगम्योऽपि गम्यते वन्द्यते यद् अवन्त्योऽपि स प्रभा अपि पूज्यते अर्थात् तस्य लोके यः सम्मानार्हः नास्ति पूजार्हः नास्ति तथापि धनम् अस्ति चेत् किं भवति सोऽपि जनः यदि धनी अस्ति तर्हि सम्मान्यते तदेव यद् अवन्त्यः अपि वन्द्यते यद् अपूज्यः अपि पूज्यते यद् अगम्यः अपि गम्यते समीपे गमने अयोग्यः अस्ति एकः परन्तु यथेष्टं धनमस्ति हस्ते तर्हि कथं भवति सः अपि किं भवति इति चेत् अगम्यः अपि गम्यते वन्द्यते यद् अवन्त्योऽपि अवन्त्यः अस्ति सः अवन्त्यः अस्ति इति नमस्कर्तुम् अयोग्यः नमस्कर्तुं कापि योग्यता नास्ति अवन्त्यः अस्ति सः तथापि सोऽपि वन्द्यते तस्यापि केनापि वन्द्य सोऽपि धनी चेत् सर्वैः वन्द्यते धनी अस्ति चेत् एवं धनस्य प्रभावः महान् भवति इत्यर्थः जनानाम् एतादृश व्यवहारे धनस्य प्रभावः एव कारणं धनम् अत्यन्तं महत्त्वपूर्णम् इति अग्रे अशनाद् इन्द्रियाणीव स्युः कार्याण्यखिलान्यपि एतस्मात् कारणात् वित्तं
सर्वसाधनम् उच्यते। अशनादिन्द्रियाणीव भोजनं वयं कुर्मः, अशनाद् इन्द्रियाणि इव भोजनादिकं कुर्मः तर्हि इन्द्रियाणि इव भवति, इन्द्रियाणां वर्धनं भवति, अर्थात् तस्य वर्धनं भवति। कार्याणि अखिलान्यपि यदा एतस्मात् कारणात् वित्तं सर्वसाधनम् उच्यते। तेन कारणेन किमस्ति, कार्याणि अखिलान्यपि सर्वसिद्धानि भवन्ति। इन्द्रिय अशनाद् इन्द्रियाणि इव अखिलानि कार्याणि अपि स्युः, धनमस्ति चेत् सर्वं भवति, किमपि तत्र न भवति इति नास्ति, सर्वं भविष्यति। एतस्मात् कारणात् किमस्ति, वित्तं सर्वसाधनमुच्यते इति उक्तं। सर्वसाधनमस्ति वित्तम् इति। अर्थार्थी जीवलोकोऽयं श्मशानमपि सेवते त्यक्त्वा जनयितारं स्वं निस्वं गच्छति दूरतः। लोके एवमपि कदाचित् भवति। यः अर्थस्य अर्थी, अर्थार्थी अर्थार्थी अयम् अर्थार्थी किं करोति, धनाकांक्षी मनुष्यः तदर्थं किं करोति, अर्थार्थी जीवलोकोऽयं श्मशानमपि सेवते। श्मशानस्यापि सः श्मशाने अपि स्थातुं सज्जः भवति। तदेव वदति अर्थार्थी जीवलोकः अयं श्मशानमपि सेवते। सः श्मशानमपि धनाकांक्षी सेवितुम् इच्छति, परन्तु अपरत्र किं वदति, त्यक्त्वा जनयितारं स्वं निस्वं गच्छति दूरतः। यदि दरिद्रः पिता अस्ति, जनयितारः जनयिता इत्युक्ते पिता, स्वं निस्वं जनयितारं त्यक्त्वा दूरतः गच्छति। अर्थात् पिता अस्ति परन्तु दरिद्रः अस्ति, तर्हि तं निस्वम् इत्युक्ते यस्य हस्ते स्वं नास्ति, धनं नास्ति, निस्वम् अर्थात् दरिद्रः, तं त्यक्त्वा, येषां सविधे धनं नास्ति तान् तु वयसा तरुणानपि न, यस्य हस्ते यः दरिद्रः अस्ति पिता, स्वस्य हस्ते धनं नास्ति, तं दूरात् परित्यज्य अन्यत्र गच्छति इत्यर्थः। तदेव तत्र वदति अर्थार्थी जीवलोकः जीवलोकोऽयं श्मशानमपि सेवते। अर्थात् अर्थार्थी अयं जीवलोकः, अर्थात् जीवलोके अस्ति सः, परन्तु सः कुत्र गत्वापि सेवां कर्तुं सिद्धः अस्ति। श्मशाने अपि गत्वा सः सेवां कर्तुं सिद्धः भवति, सेवते। निस्वं स्वं जनयितारं किं करोति, दूरतः परित्यजति, दरिद्रं पितरं दूरतः त्यजति इत्यर्थः। गतवयसामपि पुंसां येषामर्था भवन्ति ते तरुणाः अर्थेन तु ये हीना वृद्धास्ते यौवनेऽपि स्युः इति। गतवयसामपि पुंसां येषामर्था भवन्ति ते तरुणाः। वृद्धः अस्ति 80 वर्षीयः, परन्तु हस्ते बहु धनमस्ति, तर्हि जनाः वदन्ति भवान् युवकः अस्ति इति, तस्य प्रशंसां करोति। भवान् इदानीमपि बहु युवकः अस्ति इति वदति। किमर्थं, तस्य धनस्य महत्त्वं। तदेव गतवयसाम् इत्युक्ते किं भवति, एक्स्पैरी डेट् अभवत्, गतवयसाम् एक्स्पैरी डेट् अभवत्, गतं, तदापि किं भवति, पुंसां येषाम् अर्थाः भवन्ति, यस्य हस्ते धनमस्ति, ये तरुणाः तेषां तारुण्यं भवति। अर्थेन तु ये हीनाः, यस्य हस्ते धनं नास्ति, यौवनेऽपि ते वृद्धाः स्युः। अर्थात् तं कोऽपि न गणयति। अर्थात् यस्य हस्ते धनं नास्ति, सः सम्यक् युवकः अस्ति, तथापि सः वृद्धः इव। तदेव अर्थेन येषां सविधे भूरि धनमस्ति ते वयसा वृद्धाः सन्ति चेदपि जनाः तान् तरुणान् मन्यन्ते। येषां सविधे धनं नास्ति तान् तु वयसा तरुणानपि किं करोति, वृद्धान् मन्यन्ते, वृद्धाः इव गणयति इत्यर्थः। तर्हि
इदानीं तादृश धनसम्पादनं कथं कथं भवितुमर्हति इति प्रश्नः। इदानीं धनस्य महत्त्वं प्रतिपादितं, धनमेवमस्ति, धनस्य एतादृशानि महत्त्वानि सन्ति। तर्हि किम् इदानीं स च अर्थः पुरुषाणां षड्भिरुपायैः भवति। अर्थात् षट् प्रकारेण एतद् अर्थं सम्पादयितुं शक्नोति। सः किं? सः वणिक् अस्ति। सः वणिक् अस्ति इति कृत्वा तस्य चिन्तनं भिन्नं। तेन अत्र धनोपार्जन उपायाः के इति वदन्ति। स च अर्थः पुरुषाणां षड्भिरुपायैः भवति। किं किं? भिक्षया, नृपसेवया, कृषिकर्मणा, विद्योपार्जनेन, व्यवहारेण, वणिकर्मणा वा इति षट् प्रकारेण धनसम्पादनं कर्तुं शक्यते। पश्यतु, एतदेव नयशास्त्रमिति, पञ्चतन्त्रस्य नयशास्त्रं। धनार्जनस्य षड् प्रकाराः भवन्ति। के के प्रकाराः? एकं तु भिक्षाटनम्, अपरं तु नृपसेवा, कृषिकर्म, विद्योपार्जनेन, पुनः व्यवहारेण। व्यवहारः नाम किमस्ति? तत्र व्यवहारो नाम यदा यदा किं वदामः, एतद् किं वदति, तस्य व्यवहारः नाम कुसीदार्थं धनदानम् इत्यर्थः। व्यवहारः नाम किं वदामः वयं? यदा व्याजाय धनं दद्मः खलु, यदा कस्यचित् व्याजार्थं धनं दत्त्वा व्याजेन जीवनं, तदेव व्यवहारः इत्युच्यते। व्याजस्य संस्कृते कुसीदः इत्युच्यते, इण्ट्रेस्ट्। यदा वयं बैंक मध्ये धनं स्थापयामः तर्हि तद् इण्ट्रेस्ट्, व्याजः इति तद् वदति। तस्य शास्त्रे शब्दः अस्ति कुसीदः, कुसीदम् इति उच्यते। तर्हि कुसीदार्थं धनदानं नाम व्यवहारः। तदा धनं सम्पादयितुं शक्नोति। पुनः कथमस्ति? वणिकर्मणा इति। वणिकर्मणा, वाणिज्येन अपि धनं सम्पादयितुं शक्यते। तर्हि धनोपायः षट् प्रकारः: भिक्षया, नृपसेवया, कृषिकर्मणा, विद्योपार्जनेन, व्यवहारेण, वणिकर्मणा वा। तर्हि एषः एतत् सर्वं रात्रौ शय्यायां चिन्तयति। भवन्तः एवं चिन्तयतु, भवन्तः कथां न विस्मरन्तु। इदानीम् अस्माकं तस्य नाम किमस्ति? नाम विस्मृतवन्तः वा? वर्धमानकः इति वणिक्पुत्रः। सः निद्रार्थं गतवान्। निद्रां न कृत्वा सः चिन्तनं करोति एतत् सर्वं। सर्वेषामपि तेषां वाणिज्येन अतिरस्कृतः अर्थलाभः स्यात् इति वदति। तत्र किमस्ति? तस्य रुचिः कुत्र अस्ति? एतेषां सर्वेषामपि, अर्थात् षट् प्रकाराणाम् इति तत्र उक्तं। तत्र षट् प्रकाराणामपि तत्र उक्तमस्ति। तेषु सर्वेषु अपि किमस्ति? वाणिज्येन। वाणिज्यं नाम व्यवसायः। एतद् व्यापारेण सर्वेषु अपि वाणिज्येन एव तावान् धनलाभः भवति यं कोऽपि तिरस्कर्तुं न इच्छेत् इति वदति। अतिरस्कृतः अर्थलाभः, तद् कोऽपि वा तिरस्कर्तुं न शक्नोति। वाणिज्येन अतिरस्कृतः अर्थलाभः स्यात् इति उक्तं च यतः तत्र अन्येषां सर्वेषामपि उपायानां काचित् समस्या अस्ति। वाणिज्यमेव अत्युत्तमम् इति वदति। किमर्थमिति वदति? पश्यतु, कृताभिक्षानेकैर्वितरति नृपो न उचितमहो, कृषिक्लिष्टा विद्या गुरुविनयवृत्त्यातिविषमा, कुसीदात् दारिद्र्यं परकरगत ग्रन्थिशमनात् न मन्ये वाणिज्यात् किमपि परमं वर्तनमिह इति। सः एकैकं वदति, एकैकत्र कष्टं वदति इति वदति। यद्यपि धनोपार्जने षड् उपायाः सन्ति, तेषु पूर्वतनः 5 उपायाः अपि न उत्तमाः। किमर्थं न उत्तमाः? 5 उपायाः न उत्तमाः। किमर्थं न उत्तमाः? तत्र वदति, कृता भिक्षा अनेकैः,
अरे भिक्षुकाः बहवः भवन्ति, अनेकैः भिक्षा कृता, वितरति नृपो न उचितमहो, परन्तु तत्र किमस्ति, भूरि तत्र भिक्षाटनं बहवः कुर्वन्ति, तेन किं भवति, तेन तेन सम्पादयितुं बहु कष्टं भवति, अर्थात् बहवः तत्र भिक्षुकाः भवन्ति, तर्हि अल्पमेव प्राप्नोति। कृता भिक्षा अनेकैः। पुनः द्वितीयं तु किमस्ति, द्वितीयमस्ति तेन ततः भूरि सम्पादयितुं न शक्यते। किं पुनः द्वितीयमस्ति राजोपसेवनं, किमस्ति नृपसेवा इति, तदितोपि कष्टं। किमर्थं कष्टं, नृपः न उचितं वितरति, अहो नृपः न उचितं वितरति, नृपस्य हस्ते बहु धनमस्ति, राज्ञः समीपं बहु धनमस्ति, तदापि सः किं न करोति, उचितम् आवश्यकं धनं न ददाति। यदा सर्वकारसेवां कुर्वन्ति जनाः सर्वदा वदन्ति खलु, अरे अल्पमेव वेतनं प्राप्नोति, अल्पमेव वेतनं प्राप्नोति इति वदन्ति। तद्वत् अत्रापि अन्यत् किमस्ति, कृषिः क्लिष्टा, कृषिकार्यं नाम बहु कष्टं। किमर्थं कृषिः कष्टा, किमर्थं कृषिकार्यं तु महत् क्लेशकरं, कृषिकार्यं तु महत् क्लेशकरम् अस्ति। तदनन्तरं पुनः किमस्ति, विद्या, अरे अरे तत्तु बहु बहु दूरः विषयः। किमर्थं विद्या, विद्योपार्जनं नाम महत् कष्टकरं। भवन्तः एव 50 जनानां स्थितिं दृष्ट्वा ममैव कष्टम् अनुभवति। एतद् बहु कष्टेन उपविशन्ति केचन, एतत् कथं कथा समाप्तं भवति इति। विद्योपार्जनं नाम एतावत् कष्टं भवति। गुरुविनय वृत्त्या अतिविषमा। पुनः गुरुः अपि एतादृशः भवति, तस्य किञ्चित् कोपः अस्ति, कस्य किञ्चित् कदाचित् केचन गुरवः दुर्वासवृत्तयः भवन्ति, कुपिताः भवन्ति शीघ्रं। तर्हि केचन गुरवः बहु शीघ्रं कुपिताः भवन्ति, तर्हि तेषां पुरतः गत्वा कथं पठनं भवति, तत् चिन्तयितुमपि न शक्यते। विद्या गुरुविनयवृत्त्या अतिविषमा, पठनं नाम अत्यन्तं कष्टकरं। गुरूणां गुरुकुलवासः, गुरुकुलवासे क्लेशः, पुनः सर्वदा गुरोः समीपं गत्वा तथा अवनतमुखाः स्थातव्याः, एतद् अतिविषमकार्यम् एतत्। अग्रिमं कुसीदात् दारिद्र्यं, इदानीं धनं व्याजनिमित्तं वयं दद्मः, कुसीदात् दारिद्र्यं। कुसीदात् किं भवति, तत्र दारिद्र्यं भवति। कुसीद व्यवहारे तु परेषां हस्ते गतस्य किं भवति, परगरगत ग्रन्थिशमनात् इति। तत्र किं भवति, तत्र परकरगतधनस्य ग्रन्थिशमनं भवितुम् अर्हति। इत्युक्ते मूलधनस्य विनाशः भवितुम् अर्हति। मूलधनं यद् गच्छति तद् कदाचित् तस्य विनाशमपि भवितुम् अर्हति। तदेव परकरगत ग्रन्थिशमनात्, तस्य चैन् ब्रेक् भवति। अर्थात् धनं दत्तं, पुनः सः अन्यस्मै दत्तं, अन्ततः गत्वा तत् कदाचित् न प्रत्यायाति इति अस्ति। तर्हि कुसीदात् दारिद्र्यं परकरगत ग्रन्थिशमनात् न मन्ये वाणिज्यात् किमपि परमं वर्तनमिह। तेन कारणेन षष्ठः उपायः वाणिज्यमेव उत्तमम्। वाणिज्यात् अन्यत् किमपि नास्ति। वाणिज्यमेव सर्वदा योग्यम् इति अर्थः। सर्वदा योग्यं नाम वाणिज्यं योग्यम् इति। तर्हि तावदुक्त्वा इतोपि एकः श्लोकः तत्र अस्ति, तदपि वयं दृष्ट्वा वयम् अत्र समापयामः। तत्र वदति, उपायानां च सर्वेषाम् उपाय पण्यसङ्ग्रहः धनार्थं शस्यते ह्येक तदन्यः संशयात्मकः इति। उपायानां च सर्वेषामपि उपायानां किमस्ति, तत्र अन्य सर्वेषामपि उपायानां मध्ये धनार्थं सर्वेषामपि उपायानां च किं योग्यमस्ति, पण्यसङ्ग्रहः एकः उपायः। पण्यसङ्ग्रहः एकः उपायः। तत्र किमस्ति, विक्रेयवस्तूनां सङ्ग्रहः। पण्यसङ्ग्रहः, पण्यं नाम विक्रेयवस्तु। मम हस्ते किञ्चित् पण्यमस्ति इत्युक्ते मम हस्ते किञ्चित् विक्रेतुं वस्तु अस्ति इत्यर्थः। तर्हि किं करणीयं,
तत्र तस्माद् विक्रेयवस्तूनां संग्रहः सर्वेषामपि एक एव धनोपार्जनस्य उत्तमः उपायः। तेन उपायेन तु निश्चयेन धनोपार्जनं शक्यं, धनार्थं शंस्यते अर्थात् तद् योग्यम् अस्ति। अन्यः संशयात्मकः, अन्ये उपायाः तु भवति चेत् भवति, न भवति चेत् न भवति इति अस्ति। इदानीं MA पर्यन्तं पठितवन्तः, तेन धनसम्पादनं भवति इति किमपि नास्ति, भवति चेत् भवति, न भवति चेत् न भवति। भिक्षाटनं प्रातःकाले निर्गतः गृहतः, प्राप्तं चेत् प्राप्तं, न प्राप्तं चेत् न प्राप्तम् इति एवं सर्वं कृषिकार्यम् एतत् सर्वं। परन्तु पण्यसङ्ग्रहः योग्यः, तत्र अन्य उपायान् अपेक्षया एषः उपायः योग्यः इति सः चिन्तयति। पुनः इदानीं वाणिज्यं कति प्रकारकमस्ति इति अग्रे प्रतिपादयति सः। सद्य तस्य निद्राकालः एतादृशः गच्छति, पश्यतु एतादृशचिन्तनं कृतवान् सः। इदानीं तस्य चिन्तनं समाप्तं नास्ति, एतस्य चिन्तनस्य अर्धे वयं तिष्ठामः, अग्रिमचिन्तनं वयम् अग्रिमरविवासरे कुर्मः। अग्रिमे रविवासरे तस्य चिन्तनस्य अग्रिमभागः। अद्य वयं षट्प्रकाराणां धन उपायः इत्यादि, धनस्य महत्त्वं किमस्ति इत्यादि सर्वं दृष्टवन्तः। अग्रिमसप्ताहे व्यवसायविषये प्रतिपादयामि। अस्तु, इदानीं वयम् अत्र मधुकर। धन्यवादः महोदयः। इदानीं वयं शान्तिमन्त्रं गायामः, तदनन्तरम् अस्माकं कक्षायाः विसर्जनं भविष्यति। अहं शान्तिमन्त्रं गायामि, भवन्तः अपि गायन्तु। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। हरि ओम्, धन्यवादः। एका सूचना अस्ति, एकनिमेषः। हरि ओम्। अस्माकं विश्वविद्यालयद्वारा आगस्ट् 3 दिनाङ्के तत्र महत् सम्मेलनस्य आयोजनं कृतमस्ति। अहं भिन्न भवन्तः सर्वे वस्तुतः जानन्ति, अत्र ये उपविष्टाः ते सर्वेपि भिन्न एतद्वारा तस्मिन् विषये विवरणं प्राप्तवन्तः स्युः। तर्हि भवन्तः कृपया सर्वे तत्र पञ्चीकरणं कुर्वन्तु। केवलं स्वपञ्चीकरणं नास्ति, स्वपरिवारस्य जनानां पञ्चीकरणं कुर्वन्तु, स्वपरिचितानां पञ्चीकरणं कुर्वन्तु, स्वछात्राणां पञ्चीकरणं कुर्वन्तु। अत्र वस्तुतः अस्माभिः पूर्णं महाराष्ट्रे संस्कृतशक्तिः कीदृशी अस्ति इति अस्माभिः दर्शनीयमेतत्। अन्यथा कोऽपि अस्माकं ध्वनिं न शृणुयात्। तेन कारणेन एतदेक अत्यन्तमहत्त्वपूर्णविषयः। सर्वैः एतद् इदानीं सत्वरं तत् कार्ये तुर्यताम् इति मम भवतां पुरतः एकं निवेदनं। तावदेव अस्ति। अग्रिमे रविवासरे सायङ्काले 6 वादने वयं पुनः पञ्चतन्त्रेण सह मिलामः। धन्यवादः।